అందరికీ జై శ్రీరామ్. సో ఈరోజు శుక్రవారం అంటే లక్ష్మీవారం. సో ఈరోజు మనం కనకదార స్తోత్రం చదువుకుందాం. ఆ లక్ష్మీదేవి యొక్క అనుగ్రహం పరిపూర్ణంగా పొందుదాం రండి. వందే వందారు మందారం ఇందిరానంద కందలం అమందానంద సందోహ బంధురం సింధురాననం అంగం హరే పులకభూషణమాశయంతి భృంగాంగణేవ ముకుళాభరణం తమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయాః ముగ్ధా ముహుర్విదదతీవ దనే మురారేః ప్రేమత్రపా ప్రణిహితాని గతాగతాని మాలాదృశోర్మధుకరీవ మహోత్పలేయ सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निशीलतु मयि क्षणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकणीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः कालाम्बुदालिललितोरसिकैटभारे धाराधरे स्फुरति या तटिदङ्गनेव मातः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः बाह्वन्तरे मुरजितश्रुतकौस्तुभेया हारावलीव हरिणीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजिमधुमाधिनिमन्मथेन मय्यापतेत्तदिह मन्दरवीक्षणार्थं मन्दालसं चमकरालय कन्यकायाः दद्याद्दयाणुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चन विहङ्गशिशौ शन्ने दुष्कर्मकर्ममपणीय चिरायुदूरं नारायणप्रणयिनी नयनाम्बुवाहः इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृशिष्टमम पुष्करविष्टरायाः गीर्देवतीति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलि सुसंस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिविरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानपि भवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिजं कलयन्तु मान्ये श्रियत्कटाक्षकमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसजनयने सरोजहस्ते धवलतमां शुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्गस्तिविक्कनकुकुम्भमुखावसृष्ट स्वर्वाहिनीमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकादिनाथगृहिणीम् अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवीमध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनापानिनाललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरं गृह्णाते धनिकद्वारनिवासदुःखदोग्ध्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणादिकगुरुतरभाग्यभाजिनो भवन्ति ते भुवि भूतभाविताशयाः सुवर्णधारास्तोत्रं यश्शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं सकुबेरसमो भवे इति श्रीमत्शङ्कराचार्य भगवत्कृतं कनकधारास्तोत्रं सम्पूर्णम्। जय श्रीराम।